श्री दत्तात्रेय स्तोत्रम्। जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे। अस्य श्री दत्तात्रेय स्तोत्रमन्त्रस्य भगवन्नारायण ऋषिः, अनुष्टुप् छन्दः, श्रीदत्त परमात्मा देवता, श्रीदत्तात्रेय प्रीत्यर्थे जपे विनियोगः। नारद उवाच। जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते। जराजन्मविनाशाय देहि शुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोऽस्तु ते। कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु ते। ह्रस्वदीर्घकृशस्थूलनामगोत्रविवर्जिता पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तु ते। यज्ञभोक्ते च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते। आदौ ब्रह्म हरिर्मध्ये ह्यंस्ते देवः सदाशिवा मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते। भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रिय जितज्ञाय दत्तात्रेय नमोऽस्तु ते। दिगंबराय दिव्याय दिव्यरूपधराय च सदोदित परिब्रह्म दत्तात्रेय नमोऽस्तु ते। जम्बूद्वीपे महाक्षेत्रे मातापुरनिवासिने जयमानसतां देव दत्तात्रेय नमोऽस्तु ते। भिक्षे ग्रामे पात्रं हेममयं करे च दत्तात्रेय नमोऽस्तु ते। ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानगणबोधाय दत्तात्रेय नमोऽस्तु ते। अवधूत सदानन्द परब्रह्मस्वरूपिणे विदेह देहरूपाय दत्तात्रेय नमोऽस्तु ते। सत्यरूपा सदाचार सत्यधर्मपरायणा सत्याश्रय परोक्षाय दत्तात्रेय नमोऽस्तु ते। शूलहस्ता गदापाने वनमाला सुकन्धरा यज्ञसूत्रधर ब्रह्मान् दत्तात्रेय नमोऽस्तु ते। क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते। दत्तविद्यालक्ष्मी स दत्तस्वात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेय नमोऽस्तु ते। शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं शमं याति दत्तात्रेय नमोऽस्तु ते। इदं स्तोत्रं महद्दिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेय प्रसादाच्च नरदेन प्रकीर्तितम्। इति श्रीनारदपुराणे नारदविरचितं श्रीदत्तात्रेय स्तोत्रं समाप्तम्।